वास्तविकः चमत्कारः। सायङ्कालिकः कश्चन कालः। कश्चन वणिक् स्वस्य आपणं पिधाय वाणिज्यात् प्राप्तं धनं गृहीत्वा गृहं प्रति गच्छन् आसीत्। तावता कश्चन युवकः हठात् आगत्य वणिजः हस्ते विद्यमानं धनस्यूतम् आकृष्य गृहीत्वा ततः पलायितवान्। वणिक् महान्तं कोलाहलं कृतवान्। तदा बहवः जनाः सम्मिलिताः। विषयं ज्ञात्वा सर्वे धावन्तः गत्वा चोरं गृहीतवन्तः। ते तं दण्डाधिकारिणः समीपं नीतवन्तः। युवकः दण्डाधिकारिणः पादौ गृहीत्वा दैन्येन क्षमां प्रार्थितवान्। दण्डाधिकारी एतादृशं दैन्यं न असहत। सः पादेन एव तं चोरं प्रहृतवान्। पादप्रहारं प्राप्य सः चोरः दूरे पतितः। बुद्धिमान् सः एतं सदवकाशं मन्यमानः ततः पलायनं कृतवान्। दण्डाधिकारिणः सैनिकाः तम् अनुसृत्य धावितवन्तः। तावता अन्धकारः प्रसृतः आसीत्। अतः चोरः इतस्ततः धावन् पुनः पुनः मार्गपरिवर्तनं कुर्वन् आत्मरक्षणे समर्थः जातः। सः नगरात् निर्गत्य एकम् अरण्यं प्राप्तवान्। निरन्तरधावनात् सः नितरां श्रान्तः आसीत्। किन्तु कुत्रचित् अपि स्थातुं तस्य धैर्यं न आसीत्। अतः सः अग्रे गतवान्। दूरे कुत्रापि तेन एकं कुटीरं दृष्टम्। महती पिपासा तं बाधते स्म। अतः सः कुटीरं प्राप्तुं प्रयत्नं कृतवान्। किन्तु सः नाशक्तः। कुत्रचित् मार्गपार्श्वे एव सः पतितः सन् विसञ्ज्ञः जातः। अनुसृत्यागताः सैनिकाः तम् अपश्यन्तः अग्रे गतवन्तः। कुटीरे कश्चन महात्मा निवसति स्म। सः मूर्छितं युवकं दृष्ट्वा करुणया तं कुटीरं नीतवान्। प्रथमोपचारं कृतवान् च। चोरः तरुणः संज्ञां प्राप्तवान्। आर्य, भवत्समीपे स्थातुम् अवकाशं दत्त्वा माम् अनुगृह्णातु कृपया इति प्रार्थितवान् तरुणः। सः चिन्तितवान् आसीत् यत् अत्र स्थितं चेत् भटाः माम् न गृह्णीयुः। एतादृशं स्थलं प्रायः ते अन्वेषणार्थं न आगच्छेयुः एव इति। दयालुः महात्मा तं शिष्यत्वेन स्वीकृतवान्। युवकः तत्र स्थितवान्। महात्मा तं ध्यानादिकं बोधितवान्। उत्तमविचारं चापि बोधितवान्। एतस्य कारणतः सः तरुणः महात्मनः भक्तः जातः। गच्छता कालेन उत्तमं ज्ञानं सम्पादितं तेन। केषाञ्चित् वर्षाणाम् अनन्तरं सः महात्मा दिवङ्गतः। किन्तु तावता तस्य शिष्यः अपि महात्मा जातः आसीत्। सः तस्मिन् एव कुटीरे वसति स्म। बहवः तस्य शिष्यत्वं प्राप्तवन्तः। तदीया कीर्तिः देशे सर्वत्र प्रसृता। एकदा शिष्याणाम् अनुरोधेन सः नगरसञ्चारार्थं गतवान्। बहवः तस्य दर्शनार्थम् आगताः। ते विविधान् प्रश्नान् पृष्टवन्तः। एषः समुचितानि उत्तराणि उक्तवान्। ततः सर्वे सन्तुष्टाः। प्रवचनस्य अनन्तरं कश्चन वृद्धः तं साष्टाङ्गं प्रणम्य उक्तवान्, महात्मन्, मादृशः कश्चित् यदि भगवत्सान्निध्यं प्राप्तुं शक्नुयात् तर्हि सः चमत्कारविषयः स्यात्। अद्यावधि मया पाशविकं जीवनं यापितम्। पूर्वम् अहम् एतन्नगरस्य दण्डाधिकारी आसम् इति। चमत्कृतयः सम्भवन्ति मित्र। पूर्वं कदाचित् अहं भवतः पादौ गृहीतवान् आसम्। किन्तु अद्य भवान् मम पादौ गृह्णन् अस्ति। किम् एषः चमत्कारविषयः न? यदि चोरे भगवतः कृपा भवेत् तर्हि चोरग्रहीतरि कृते वा सः न भवेत् इति हसन् पृष्टवान् सः महात्मा। निवृत्तदण्डाधिकारी महात्मनः कथनस्य आशयम्
अनवगच्छन् आश्चर्येण इतस्ततः दृष्टवान्। तदा महात्मा पूर्वतनघटनां सङ्ग्रहेण विवृत्य स्वस्य प्रगतेः कारणं निवेदितवान्। वृद्धः निवृत्तदण्डाधिकारी महात्मनः पादौ सुदृढं गृहीतवान्। तस्य नेत्राभ्यां पश्चात्तापाश्रूणि आगतानि। कथा समाप्ता।